Okay. Please sit comfortably wherever you are. Bring attention inside you. Feel your body sitting. Relax your body. Feel your mind state. Relax your mind. And resting into awareness, resting into consciousness. And as we rest into our awareness, we feel our bodily sensations. We feel our mind states, emotions, thoughts. And for time being, we accept them as they are without any aversion or attachment or clinging. We will start by chanting Om 4 times, because in a Sakshi Bhav, we rest into awareness, we feel our body, we feel our mind, but in these experiences that are happening in mind and body, we come to know them in a light of Paramatma, Parabrahma, and Omkar is one of the sound that is exactly same as that Paramatma. It's also its name and it's also its energy. So we will start by chanting Om 4 times. Take a nice breath in. Let's chant, being one with name, with love, devotion, oneness. ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वर नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तम सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्यय सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वर स्वयंभुः शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राय शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतश्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो
माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमा अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजा भवा अहत्संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषु चिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुज भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मे आत्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षिपिविष्टप्रकाशनः ओजस्तेजोदुतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दुसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगाधिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तचित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तप्रतिष्ठितः
स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरः शौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवाक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परर्दिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवपृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रत्संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विणस्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञ ईज्यो महेजश्च क्रतुसत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोम पुरुजित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणकनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृक्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः
श्रीधर श्रीश श्रीनिवास श्रीनिधी श्रीभावनः श्रीधर श्रीकर श्रेय श्रीमालोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो अमितविक्रमः कालनेमिनिहा वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्तः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतार्णप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भुतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः ऐकोनैकसवकः किं यत्तत्पदनमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरहाविषमशून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरा तेजो वृषोदधिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्भ्युवश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुरतस्थितः शत्रुजिश्चतुर्तापनः न्यग्रोधोदुम्बरो श्वत्तश्चाणुरान्द्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगिशः सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुद्भुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः
अनंतो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विणः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्युर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशा अनादिर्भूर्भुवो लक्ष्मी सुविरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदप्रणवप्पणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितिशः पापनाशनः शङ्खबृन्नन्दकी चक्री शार्गदन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वासुदेवोऽभिरक्षतु ॐ नमः इति स्वातीताई okay. आपली प्रेयर ह्याची प्रेयर म्हणते आय से प्रेयर आणि स्वातीताई कॅन डू पदार्थ आपले गम गणपते नमा ते ह्याची गुरुतत्व श्लोक Before we start our Akshara Japamala, we'll bow down to Sri Sadguru and do our prayer. Gurur Brahma, Gurur Vishnu, Gurur Devo Maheshwaraha, Guru Sakshat Parabrahma, Tasmai Shri Gurave Namaha. गुरवे नमः गुरवे नमः. We'll also bow down to Sri Ganesh, Sri Devi, and Brahma, Vishnu, Mahesh, all five tattvas, and we'll chant our prayer. इस ब्रह्मांड के सर्व देवी देवता, साधु संत, पंचमहाभूत देवता, अक्षर देवता, नवग्रहादि देवता, मातृदेव, पितृदेव, गुरुदेव, वास्तुदेव, स्थान देवता, इन सबको विनम्रता पूर्वक प्रणाम करते हुए प्रार्थना करती हूँ कि इस क्षण से मेरे संपर्क में आने वाले हर एक व्यक्ति के जीवन में मेरे दर्शन से, स्पर्श से, संभाषण से और स्मरण से सुख, शांति, समृद्धि, उत्तम आरोग्य और निरोगी दीर्घायुष्य का लाभ हो। उनकी सत्सद विवेक बुद्धि जागृत होकर उनसे सत्कार्य सत्कर्म हो। मेरे सब कुटुंबियों के जीवन में सुख, शांति, समृद्धि, उत्तम आरोग्य तथा निरोगी दीर्घायुष्य का सबको लाभ हो। हमारी सत्सत विवेक बुद्धि जागृत होकर हमसे सत्कार्य सत्कर्म हो और इस जीवन का यथार्थ सार्थक हो।
यही परमेश्वर चरणी प्रार्थना. श्री राम. Okay, today we are going to focus on our chakras, and each chakra we will do 10 times. Last one we will do from Om to Om, all those the 11th avarta, and 12th will be to go in reverse to release our all toxins and bad things. So let's focus. Our first chakra is Vishuddhi chakra, which is located at your neck here, and it means you have to see parallel on your spinal cord. That's like the top, and it's a Akash Tattva. Our mudra is our middle finger and thumb together, and the letters are from Om to Aha. So let's say that 10 times, focusing on that point. Om. Am, im, rum, rum, aim, aha. Am, im, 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 rum, aim, aha. Om. Let's bring our attention to Anahat Chakra, which is located just behind our heart, is associated with our Vayu Tattva, and the mudra is press your index finger by thumb and other fingers are together. Letters are from Kam to Thum. Kang Kham Gang Kham Nam. Chum chum zum zum yum. Tum tum. Kang kham gang kham nam. Chum chum zum zum yum. Tum tum. Kang kham gang kham nam. Chum chum zum zum yum. Tum tum. Gang kham gang kham nam. Chum chum zum zum yum. Tum tum. Gang kham gang kham nam. Chum chum zum zum yum. Tum tum. Gang kham gang kham nam. Chum chum zum zum yum. Tum tum. Gang kham gang kham nam. Chum chum zum zum yum.
Tam tam. Gam kham gam gham nam. Cham cham zam cham yam. Tam tam. Let's bring our focus to Manipur chakra, which is located behind belly button on spinal cord, is associated with our fire tattva, and the mudra is your cover your thumb with four fingers, and the letters are from dum to fum. There are 10 letters. So let's focus at that point. Dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum, dum dum num, tam thum dum dum num, pum fum. Let's bring our attention to Swadhisthana chakra, which is between our Manipur and Muladhara, and actually it's located just kind of 4 fingers below your Manipur chakra. It's associated with your Jala Tattva, and the mudra is your small finger and thumb together. Letters are from bum to lam. So let's focus at that point. Bam bam mum, yam ram lam. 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 And the bottom chakra is Muladhara, which is the beginning of our spinal cord, located below the beginning. And it is associated with our earth element, and it has 4 petals. Word letters are from Vam to Sam. And mudra is your ring finger and thumb together. Vam sham sham sam. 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 Vam sham sham sam.
And then let's bring attention to our Ajna Chakra located in the middle of your forehead here, just little below your brain and above your eyebrows. And the whole body is that Ajna Chakra, as it name, is controlling the entire body. And the letters are Hum, Ram, Ksham. The mudra is your index finger and thumb together, and other three fingers are together. Hum, Ram, Ksham. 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 And the top chakra, which is Sahasrara chakra, which is located right on your head, and that's kind of Paramatma. We have to focus on that. So that's the main thing. So the letters are Om and Nyam. Mudra is same mudra what we did for Ajna Chakra. Om Nyam. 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 Om Am Im Rum Rum Aim Aha Gam Nam Cham Jam Yam Tam Dum Nam Tam Dum Nam Pam Bam Mam Yam Lam Sham Ham Ram Nyam. Om. And let's reverse it from bottom to top. Om Nyam Sham Ram Ham Sham Lam Yam Bam Pam Nam Dam Tam Nam Tam Nyam Cham Nam Kam Aha Om Om Aim Rum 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 Om Im Am Om. Let's chant few times Shri Ram, Jai Ram, Jai Jai Ram. The Ram, Atma Ram is residing in our Atma. So let's say that. Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram.
Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram. Shri Ram, Jai Ram, Jai Jai Ram. Please rub your hands on each other to generate that heat, and that heat along with energy. Put it on your face, blink eyes couple of times, and then take those palms all over on your body to give again energy to your body. Bring it back, open your eyes, look at your palm, do namaskar, and let's offer our upasana at Bhagwanta's feet and ask for his forgiveness that whatever mistakes we did, please forgive us. And the water in front of you, blow 3 times and say Amrutot Bhava and drink that water.